अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 10:00 छात्रैः सह कुर्यात् परीक्षा पे चर्चा इति कार्यक्रमान्तर्गतं संवादम्। उक्तवान् असौ यत् परीक्षा सम्बद्धेषु अनेक हृदयग्राहि विषयेषु भवेत् संवादः। संसदः सदनद्वये नैजसदस्य व्यवसायं समेत्य अनेकानि विशिष्टानि विधायिकार्याणि सूचिबद्धानि। लोकसभायां स्यादैषमः अर्थसङ्कल्पसत्रम् अवलम्ब्य विशिष्य चर्चा। गृहमन्त्रिणः अमितशाहस्य जम्मूकश्मीरप्रवासः अद्य। सुरक्षा विकासकार्याणां कुर्यादसौ तत्र समीक्षाम्। देशस्य सुरक्षायै हुतात्मभटाः ये तेषां परिवारं सम्मिल्य अर्पयेत् नियुक्तिपत्राणि अपि तत्र गृहमन्त्री। संयुक्तराज्य अमेरिके ईरान देशयोः मध्ये परमाणुवार्ता अद्य। मस्कट इत्यत्र प्राप्तं देशद्वयस्य प्रतिनिधिमण्डलमपि। ईरान देशः तावत् वार्ताक्रमे परमाणुप्रकरणम् एव अवलम्ब्य दृढतया स्थिरः। क्रीडावार्तासु अंडर-19 क्रिकेट वर्ल्ड कप इत्येतस्यां प्रथितप्रतियोगितायाम् अन्तिमा निर्णायिका स्पर्धा अद्य। प्रबलं भारतदलं सम्मुखीकुर्यात् इंग्लैण्डदलम् अद्य। षष्ठवारं प्रतियोगिताम् एतां विजेतुं सन्नद्धं स्यात् भारतीयं दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 10:00 छात्रैः सह परीक्षा पे चर्चा इत्याख्यस्य प्रथितस्य प्रतीक्षितस्य अपि कार्यक्रमस्य नवमसंस्करणमाध्यमेन संवादं कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी एतद्विषयकं स्वमनोगतं सामाजिके सञ्चारपटले एक्स इत्यत्र लिखितवान् यत् एतद्वारं परीक्षा पे चर्चा इत्येतत् कार्यक्रमावसरे परीक्षासम्बद्धेषु अनेक हृदयग्राहि विषयेषु चर्चा जायेत इति। संसदः सदनद्वये नैजसदस्य व्यवसायं समेत्य अनेकानि विशिष्टानि विधायिकार्याणि सूचीबद्धानि सन्ति। लोकसभायां तावत् ऐषमः अर्थसङ्कल्पसत्रम् अवलम्ब्य अपि चर्चा जायेत। प्रश्नकाले विभिन्नमन्त्रालयाः अपि पृष्टाः भवेयुः। शून्यकाले च सांसदाः लोकहितसम्बद्धानि प्रकरणानि अपि चर्चार्थं समक्षम् आनेयुः। केन्द्रीय गृह सहकारिता मन्त्री अमितशाहः द्विदिवसीयप्रवासे जम्मूकश्मीरं प्राप्तः। तत्र विमानपत्तने उपराज्यपालः मनोज सिन्हा गृहमन्त्रिणः स्वागतं विहितवान्। गृहमन्त्री अद्य द्वितीये दिने अनेककार्यक्रमेषु प्रतिभागं कुर्यात्। असौ अद्य राज्ये सुरक्षा विकासकार्याणां समीक्षया सह कठुआ जनपदे सीमारक्षिसंस्थात्रयोः गुरुणां बोबिया इत्येतयोः निरीक्षणमपि कुर्यात्। सहैव 6 योजनानाम् आङ्किकीयमाध्यमेन लोकार्पणं शिलान्यासमपि कुर्यात्। एतदवसरे गृहमन्त्री देशस्य सुरक्षायै हुतात्मभटाः ये तेषां परिवारं सम्मिल्य नियुक्तिपत्राणि अपि अर्पयेत्। ह्यः केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः नवदिल्ल्यां भारत टैक्सी इत्येतस्य उपक्रमस्य समारम्भं विहितवान्। तावत् एतस्य हि उपक्रमस्य अन्तर्गतं चालकानां लाभपूर्त्यर्थं स्वामित्वगतः अधिकारः प्रदास्यते। एतेन साकमेव तेषाम् आर्थिकीं सामाजिकीं च सुरक्षां सुनिश्चेतुं वृद्धावस्थावेतनागोपयोः अपि लाभः प्रदास्यते। केन्द्रीयमन्त्री अमित शाहः एतदवसरे प्रतिपादितवान् यत् वर्षत्रयाभ्यन्तरे कश्मीरतः कन्याकुमारीं यावत् द्वारकातः कामाख्यां च यावत् सम्पूर्णे अपि देशे भारत टैक्सी इत्याख्योपक्रमः अस्माकं सारथितुल्यानां कारयानादिचालकानां कल्याणस्य बृहत्तममाध्यमत्वेन भविष्यति इति। मुझे पूरा विश्वास है कि 3 साल के अंदर कश्मीर से कन्याकुमारी और द्वारिका से कामाख्या तक
पूरे देश भर में ये सहकार टैक्सी हमारे टैक्सी सारथियों के कल्याण का एक बहुत बड़ा माध्यम बनने जा रही है। यूपीएससी इति नाम्ना प्रथितः संघलोकसेवायोगः नागरिकसेवापरीक्षायाः प्रवर्तमानवर्षात् सेवारतप्रत्याशिभ्यः पात्रतानियमेषु व्यापकपरिवर्तनानि विहितवान्। नवीनप्रावधानानुसारं यदि कश्चिदपि अभ्यर्थी पूर्वतः भारतीयप्रशासनिकसेवायाम् उत भारतीयविदेशसेवायां रतः अस्ति तर्हि असौ विना त्यागपत्रं नागरिकसेवापरीक्षायाः प्रक्रियायाम् इतः अग्रे न सम्मिलितुमर्हति न च पूर्वपदं धारयितुमर्हति। यदि असौ पुनः परीक्षां दातुमिच्छति तर्हि तेन पदात् अनिवार्यतः त्यागपत्रं दातव्यम्। एवमेव भारतीय आरक्षिसेवाधिकारिभ्यः पुनः भारतीय आरक्षिसेवायाम् उन्नतपदप्राप्त्यर्थं विकल्पः न भविष्यति। अन्य समस्तसेवासु यासु भारतीय आरक्षिसेवा अपि सम्मिलिता अस्ति तासु केवलम् एकवारम् उन्नतपदपरिष्कारस्य अवसरः भविष्यति। अवसरः एषः नियुक्तेः परं केवलम् आगामिवर्षद्वयं यावदेव नियतः भविष्यति। अतः पश्चात् विना त्यागपत्रं नागरिकसेवापरीक्षायाम् उपवेष्टुं न सम्भविष्यते। एतन्नियमनं प्रवर्तमाननागरिकसेवापरीक्षातः एव विधीयमानमस्ति। केंद्रीय मंत्री डॉक्टर जितेंद्र सिंहः 1 लाख कोटि रूप्यकात्मकस्य शोध विकास नवाचार निधेः अन्तर्गतं प्रविधि विकास परिषदः RDI फर्स्ट कॉल इत्येतस्य समारम्भं विहितवान्। एतस्याः योजनायाः उद्देश्यं नैजक्षेत्रैः कृतानां शोधानां तद्गतविकासस्य च दृढीकरणमस्ति येन प्रयोगशालासु कृताः शोधाः वास्तविकरूपेण जगति उपयोगार्थम् उपलब्धाः भवेयुः। एतस्मिन् क्रमे केंद्रीय मंत्री जितेंद्र सिंहः उक्तवान् यत् एतेन पदक्षेपेण न केवलं शोधविकासक्षेत्रयोः नूतनमार्गः सृष्टः भवेत् अपितु देशे नवाचारः अपि अभिवृद्धः स्यात्। नैजक्षेत्रीयाः तावत् इतः परं विज्ञानप्रविध्यादिप्रकल्पेषु अधिकनिवेशं कर्तुं प्रेरिताः भवेयुः इत्यपि विशेषतः अवधातव्यं तथ्यम्। We have heard of governments asking philanthropists or the CSR investors to raise funds, but we have not heard of government funding the private sector. And there's a very noble thought behind that, because to an extent sometimes, to be fair to the private sector, I feel they have also been taken by surprise, because they never thought that we'll open up the nuclear sector also one day, or the space sector. So some of those sectors which most of us had reconciled would always confine to the public sector, as the convention had been for the last 6-7 decades. And for that I must appreciate and thank Prime Minister Shri Narendra Modi because of his out-of-box thinking. उत्तराखण्ड प्रशासनेन राज्यस्य मदरसा बोर्ड इत्येतस्य समापनदिशि निर्णयं कुर्वता उत्तराखण्ड राज्याल्पसंख्यक शिक्षा प्राधिकरणस्य संघटनं विहितमस्ति। विशेष सचिवस्य डॉक्टर पराग मधुकर धकाते इत्येतस्य अनुसारं 26-20सहस्राब्दिका जुलाई मासात् नवीना व्यवस्था प्रवर्तेत। मदरसा इत्येतेभ्यः उत्तराखण्ड शिक्षा परिषदा च साक्षात् मान्यता दीयेत। यदर्थं डॉक्टर सुरजीत सिंह गान्धेः अध्यक्षतायां समितिः अपि संघटिता अस्ति, यत्र अल्पसंख्यकसमुदायानां शिक्षाविदः सम्मिलिता भवेयुः। मदरसा बोर्ड इत्येतस्य अध्यक्षः तावत् एतत् परिवर्तनम् ऐतिहासिकं प्रतिपादयन् उक्तवान् यत् एतेन छात्रेभ्यः गुणवत्तापूर्णशिक्षायाः मार्गः स्पष्टतरः स्यात् इति। मुख्यमंत्री श्री पुष्कर सिंह धामी जी को बधाई और आभार व्यक्त करता हूं कि उन्होंने आज अल्पसंख्यक शैक्षिक प्राधिकरण का ऐलान किया, और तमाम जो चेयरमैन और उसके मेंबर्स हैं उन्हें भी मैं दिल की गहराइयों से मुबारकबाद पेश करता हूं और आशा करता हूं कि सरकार ने जो ये कदम उठाया है इससे तमाम अल्पसंख्यक समाज के जो बच्चे हैं उन्हें गुणवत्तापूर्ण एजुकेशन मिलेगी और मदरसों में पढ़ने वाले बच्चों का भी फ्यूचर अच्छा होगा। दिल्ली प्रान्तस्थ संस्कृति विकास संस्थान न्यासस्य दिल्ली विश्वविद्यालयवर्ति कमला नेहरू महाविद्यालयीय संस्कृत विभागस्य च संयुक्त तत्त्वावधाने ऐषमः अन्ताराष्ट्रिय संस्कृत विदुषी सम्मेलनं नातिचिरमेव समनुष्ठितम् अभवत्। सम्मेलनस्य एतस्य विषयः राष्ट्रिय संचेतना अथ तत्तद्युगिना नारी च इति आसीत्।
सम्मेलनोद्देश्यं तावत् भारतीय इतिहासस्य भारतीयसंस्कृतेः च विभिन्नयुगेषु राष्ट्रियसञ्चेतनानुगुणं नारीणां विशिष्टभूमिकावगमनम् आसीत्। सम्मेलनस्य उद्घाटनं राजस्थानराज्यस्य गृहराज्यमन्त्री जवाहर सिंह वेधमः सदीपप्रज्वालनं विहितवान्। अत्र सम्मेलने संस्कृतक्षेत्रे प्रख्याताः प्रोफेसर मीरा द्विवेदी, प्रोफेसर शशिप्रभा कुमारः अथ अन्याः च पञ्चविदुष्यः विशिष्य सम्मानितं गताः। सम्मेलनक्रमे तावत् राजस्थानराज्यस्य गृहराज्यमन्त्री जवाहर सिंह वेधमः संस्कृतमन्त्रशक्तिं विशिष्य प्रख्यापितवान्। उन लोगों ने समय समय पर अपने शोध करके समाज में एक संदेश देने का काम किया है और संस्कृत के शब्दों में वो शक्ति है। जब मंत्रोच्चारण से अग्नि प्रज्वलित हो जाती हो, मंत्रोच्चारण से वातावरण की शुद्धि हो जाती हो, मंत्रोच्चारण से व्यक्ति के शरीर में पैदा हुए रोग में सुधार होने की व्यवस्था हो जाती हो, तो वो मंत्र हमारे संस्कृत के शब्दों में ही उल्लेखित है। सम्मेलने तस्मिन् हिन्दूमहाविद्यालयस्य संस्कृतविभागीयः आचार्यः प्रोफेसर विजय गर्गः पाश्चात्यसंस्कृतेः अपेक्षया भारतीयसंस्कृत्यां संस्काराणां गुरुत्वं विशिष्य प्रतिपादितवान्। अन्य संस्कृतियों में भी जो ज्ञान है, ज्ञान की परंपराएं हैं, उनको धारण करते, लेकिन चूंकि हमें चकाचौंध आकर्षित करती है, उसको हम देखते हैं और इसलिए हम उसके प्रति आकर्षित होते चले जाते हैं, उसको अपनाते हैं। ये नहीं देखते कि उसके दुष्प्रभाव क्या हैं और वो दिखाई दे रहे हैं। इसी चिंतन के कारण, इसी कारण से भारतीय जनमानस को साथ में जोड़ने के लिए जो लोग पथभ्रष्ट होते जा रहे हैं, जो हमारी अपनी नई पीढ़ी, आप देखते हैं बिल्कुल कि रोड रेज के केसेस जो होते हैं वो क्या होते हैं, और जो अनेक प्रकार की बुराइयां प्रचलित होती चली जा रही हैं, वो केवल इसलिए हैं कि हम अपनी संस्कृति से धीरे धीरे दूर होते चले जा रहे हैं। और सच बात यही है कि जिस वृक्ष में संस्कार का, उसके मूल में संस्कारों का जल नहीं प्रवाहित होगा तो सूख जाएगी। संयुक्तराज्य अमेरिके ईरान देशयोः मध्ये परमाणुवार्ता अद्य आचरिता स्यात्। मस्कट् इत्यत्र देशद्वयस्य प्रतिनिधिमण्डलम् अपि प्राप्तमस्ति। ईरान देशः तावत् वार्ताक्रमे परमाणुप्रकरणम् एव अवलम्ब्य दृढतया स्थिरः अस्ति इति विशेषतः अवधातव्यतथ्यम्। वार्तामाध्यमेन तावत् देशद्वयगतः सम्बन्धः भविष्यार्थं निर्धारितः स्यात् इति अपि अनुमीयमानमस्ति। नाइजीरिया देशस्य पश्चिमवर्ति क्षेत्रे शस्त्रधारी चरमपन्थिनः ग्रामद्वयम् आक्रम्य 62,100 जनानां हत्यां विहितवन्तः। एतदाक्रमणम् अचिरमेव क्वारा राज्यस्य वोरो नुकु इत्येतयोः ग्रामयोः अभवत्। स्थानीयः सांसदः मोहम्मद उमर इत्यसौ उक्तवान् यत् आक्रमणं लकुरावा नामकेन संघटनेन तत्र विहितं। तत्र रेड क्रॉस इत्येतस्याः संस्थाशाखायाः सचिवः अयोदेजी इमैनुअल बाबा वोमो इत्यसौ उक्तवान् यत् अस्मदीया संस्था हत्यास्थलं यावत् गन्तुं समर्था न जाता अस्ति, यतः तत् दूरस्थं क्षेत्रम् इति। एतां दुर्घटनामभिलक्ष्य प्रान्तस्य गवर्नर इत्येतस्मिन् पदे आसीनः अब्दुल रहमान अब्दुल रजाक इत्यसौ नरसंहारपरं बीभत्सम् आक्रमणम् एतत् भृशं विनिन्दितवान्। अंडर-19 क्रिकेट वर्ल्ड कप इत्येतस्यां प्रथितप्रतियोगितायाम् अन्तिमा निर्णायिका वा स्पर्धा अद्य जायेत। प्रबलं भारतदलम् इंग्लैण्डदलमद्य सम्मुखीकुर्यात्। षष्ठवारं प्रतियोगितामेतां विजेतुं सन्नद्धमस्ति वस्तुतः भारतीयं दलम् इत्यपि क्रीडाप्रेमिभिः विशिष्य ज्ञातव्यम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।